व्यापिता हेम कुम्भैः सानिध्यं पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीवनभगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनी श्रियं देवी उपमये श्रीर्मादेवी दुषता कांशोऽस्मितां हिरण्यचाकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामिहोपामयि श्रियम् चन्द्रां प्रवासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां गृहे आदित्यवर्णे तपसोऽभिजातो वनस्पतिस्तव वृक्षोतबिल्वः तस्य फलानि सानुदन्तु या अन्तरायाश्च भार्या लक्ष्मी उपैतु मां देवसः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे सुत्पिपाशामलां ज्येष्ठां अलक्ष्मीं नाशयाम्यहम् अभूतिवासवृद्धिं च सर्वां निर्णुरमे गृहात् ग्रन्थद्वारा गुणाधर्षां नित्यपुष्टां करीशनीम् ईश्वरीं सर्वभूतानां तामिहोपाभये श्रियम् मनसा काममाकूतिम् वाचः सत्यवशीमहि पशूनां मयि श्रीश्रयतां यशः कर्तमेन प्रजा भूता मयि सत्त्ववकर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपादिनन्तु सिद्धानि चिक्रीडावसये गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं दिग्गलां पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मीं यातवेदो महावः आद्रां याकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीं वनभगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वां विन्देयं पुरुषानहम् यः श्रीकृष्णो भूत्वा यूयादमयमन्वहम् सूक्तं पञ्चदशरथं च श्रीकामः शतकं जपे पद्मानने पद्मवे पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं महि सन्निधत्स्व पद्मानने पद्मऊरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लवाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे दुषतां देवी सर्वकामाश्च देहि मे पुत्रपौत्रधनं धान्यं हस्त्यस्त्वाश्वरतीरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विनां वैनतेय सोमं पिब शुभं पिबतु विग्रहः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः
भवन्ति कृतपुण्यानाम् भक्त्या श्रीशुद्धजापिनाम् शरसिजनिलये सरोजहस्ते धवलतराशु गगन्तमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् विष्णुपत्नी क्षमां देवी माधवी माधवप्रिया लक्ष्मी प्रियसखी भूमि नमाम्यच्युतवल्लभा महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दमा श्रीरश्चिक्लीकारिति विष्णुकाः ऋषया श्रियमन्त्राश्च श्रीर्देवीर्देवतापताः ऋणरोगादिदारिद्र्य पापदुर्लभमृत्यवः भयशोकमनस्ताप नश्यन्तु मम सर्वदा श्रीर्वर्चस्वमायुष्यमारोग्यमाभिलाक्षोभमानम् महीयते धनं धान्यं पशुं गौपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ या श्री स्वयं सुकृतिनां भवनेषु लक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजना प्रवश्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वम् तां त्वां नतास्म परिपालय देवि विश्वम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं नभसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिध्यानगम्यं वन्दे विष्णुभावयहरं सर्वलोकैकनाथं सशक्तचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं भुजवाङ्गे बिहारी लाल की